श्री त्रिपुरा सुन्दरी उपासना क्रम श्री सौन्दर्य लहरी शंकराचार्य रचित सौन्दर्य लहरी यहाँ प्रस्तुत गरिरहेको छु, जो संस्कृत भाषामा यसको महत्त्व र स्तुति गान आदि शंकराचार्यबाट जगदम्बाको अत्यन्त अद्भुत अति रहस्यपूर्ण स्तुति गान वन्दना जो आदि शंकराचार्यबाट भएको थियो, त्यही मैले उहाँले रचना गर्नुभएको यो सौन्दर्य लहरीको पंक्ति श्रद्धालु भक्तजनहरूमा सादर वन्दना गर्दै निवेदन गरेको छु। संहितां भागवतमत रहस्यं चतुर्विंशवचक्रैश्च शक्तिचक्रैश्च पञ्चवी शिवशक्तिमयं ज्ञेयं श्रीचक्रं शिवयोर्वपु इत्यादौ शक्तिचक्राणि त्रिकोणोकोणदशरद्वितीय चतुर्दशो कोणात्मकानि पञ्चचक्राणि शिवचक्राणि तु अष्टदलो षोडशदलमेखलात्रितय मुकुरत्रयात्मकानि ते अतः शक्तिचक्राणां बाह्यत शिवचक्राणि शिवस्य शक्तिबाह्यत्वायोगात् तानि शिवचक्राणि बिन्दुरूपेण कृप्य शक्तिचक्रान्तरे स्थापितानि अतएव बिन्दु शिवचक्रचतुष्टयात्मकः शक्तिचक्रेषु पञ्चसु वेशनोवान् समाप्तम् इति शिवशक्त्योरैक्यमिति केचित् अन्ये तु बिन्दु त्रिकोणयोरैक्यम् अष्टकोणाष्टदलाम्बुजयो दशारयुग षोडशदलाम्बुजयो चतुर्दशारगोपुरयोरैक्यमम् अनेन प्रकारेण शिवशक्त्योरैक्यमित्याहो अत्रं बिन्दुशब्देन शिवचक्रचतुष्टय प्रतिनिधीभूतो वर्तुलाकारो लक्ष्यते न तु चतुष्कोणमध्यवर्तिं बिन्दु स तु सहस्रकमलान्तर्गतः आधारस्वाधिष्ठान दशदल प्रकृतिभूत शिवशक्तिमिलनाभीष्टतनो साधक्यां शिवशक्तिमिलनाभीष्टतनो साधक्यां षड्विंशतत्वम् तीन स नादबिन्दुकलानामैक्यं नास्ति तस्यं नादबिन्दुकलातीतत्वात् तच्च पुरस्तात् प्रपञ्चयेप्यते अतएव सहस्रकमलान्तर्गत चन्द्रमण्डलमध्यवर्ती सुधा सिन्दूरेव भगवत्या विहारणस्थानमिति सहस्रारे पद्मी सहरसि पत्या विहरसि इति सुधा सिन्दूरो मध्ये इति च श्लोकद्वयस्य यवार्थ इति रहस्यम् एवमेवार्थं भैरवयामले चन्द्रज्ञानविद्यायां शिव आह पार्वतीम् चतुर्भि शिवचक्रैश्च शक्तिचक्रैश्च पञ्चभि नवचक्रैश्च संसिद्ध श्रीचक्रं शिवयोर्वपो
कोणमष्टकोणं च दशकोणद्वयं तथा चतुर्दशार्चैतानि शक्तिचक्राणि पञ्च च बिन्दुचाष्टदलं पद्मं षोडशपत्रकं चतुरश्च च चत्वारि शिवचक्राण्यानुक्रमात् त्रिकोणे बैन्दवं श्लिष्टम् अष्टारे अष्टदलाम्बुजम् दशारयो षोडशारं गुहं भुवनचक्रे शैवनामापि शाक्तानां चक्राणां च परस्परम् अविनाभावसम्बन्ध यो जानाति स चक्रवित् त्रिकोणाष्टकोणं च दशकोणद्वयं तथा मनुकोणं चतुष्कोणं कोणचक्राणि षट्क्रमात् मूलाधारं तथा स्वाधिष्ठानं च मणिपूरकं अनाहतं विशुद्ध्याख्या माज्ञाचक्रं विदुरुबुधा तवाधारस्वरूपाणि कोणचक्राणि पार्वती त्रिकोणरूपिणी शक्ति बिन्दुरूप शिव स्मृतम् अविनावसम्बन्ध तस्मात् बिन्दु त्रिकोणयो इति हितं पूर्वम् अधोमुखं चतुष्कोणं शिवचक्रात्मकं विदु इत्यानुसारेण अधोमुखानि चत्वारि त्रिकोण शिवात्मकानि इत्युक्ते शिवचक्राणि बाह्यानि तद्रूपेणावस्थितिनि इत्येवं परेति ध्येयम् यद्वा कौलमतानुसारेण अधोमुखानि चत्वारि त्रिकोणानि शिवात्मकानि ऊर्ध्वमुखानि पञ्च त्रिकोणानि शक्त्यात्मकानि कौलमते संहारक्रमेण लेखने नवत्रिकोणात्मकं श्रीचक्रम् एतत् सर्वचतुर्भिः श्रीकण्ठै इत्यादि श्लोक व्याख्यानावसारे वक्तव्यमपि सहस्रारे पद्मे सहरसि पत्या विरसे इत्यत्रावश्यं वक्तव्यत्वात् उभयोपयोगितया अत्रैव किञ्चित् कथितं विस्तरस्तु तत्रैव वार्ताय सुधाधारासारै चरणयुगलन्त विगलितै प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नायमस वाप्यं स्वां भूमिं भुजगनीव मध्योष्टवलयं स्वात्मानं कृत्वा स्वपीसि कुलकुण्डे कुहरिणी सुधाया अमृतस्य धारणामासारये सम्पातये अत्रासारशब्द एव धारासम्पादवचनम् इति धाराशब्दसाचर्यात् आसारशब्द सम्पातमात्रवचनम् इति न पौनरुक्त्यम् यदा सुधाया आधारभूता आसरा धारासम्पातः तै चरणयुगलान्त विगलिते चरणयुगलस्य पादारविन्द द्वितीयस्य अन्तर्विगलिते मध्यप्रदेशात् स्रवद्भिः प्रपञ्चं द्विसप्ततिसहस्रसङ्ख्याक नाडीमार्ग सिञ्चन्ति सेक्त्री पुनरपि सेचनान्तरमपि दशाम्नायमस चन्द्रसकाशात् दशाम्नायमः शब्दतो यामलेषु कलानिधौ प्रसीदरहस्यं सुधायाम् आम्नयो गुणामाधिक्यमिति यावत् तदात्मकं कान्तिर्यमेष रसाम्नायमः इति व्युत्पत्ते अवाप्ये प्राप्यं स्वां स्वकीयां भूमिम् आधारचक्रं भुजगनिवं सर्पसदृशम् अद्योऽष्टवलयम्
अधिष्ठित कुण्डलानां विशेषं सों निजात्मानं कृत्वा धृत्वा स्वस्वरूपमवलभ्य उषित्वा सुपीशी निन्द्रासि कुलकुण्डले कुपृथिवी तत्त्वं लीयते यत्रं तत्कूलम् आधारचक्रम् लक्षणयां सुषुम्ना मार्ग कुलभीत्युच्यते अतएव कौला कुलपूजा आधार सेवका इति कौलत्वं तेषामिति रहस्यम् यदुत्तरत्र प्रस्फुर्यते कुलमार्गस्य सुषुम्नायां मूले यत्कुण्डं कमलकन्दाकारम् आधारकन्दं तस्मिन् कुहरिणी कमलकंद मध्ये स्थित छिद्रतुल्यं छिद्रं यस्य कुण्डस्य तत्तोत्तमम् आधारकंद मध्ये स्थित सुशीर मध्ये विशतन्तुनिवां तत्रं कुण्डलिनी शक्ति वर्तते इति तात्पर्यम् अत्रेथं पदयोजन हे भगवती चरणयुगलान्त विगलितै सुधाधारासारै प्रपञ्चं सिञ्चन्ति रसाम्नायमस साकाशत स्वां भूमि पुनरप्यावाप्ये भुजगनीव मध्ये उष्टबलयं स्वात्मानां कृत्वा कुहरिणी कुलकुण्डे सोपीसी अत्रेदमनुसन्धेयम् शिरस्थितं चन्द्रमण्डलं सर्वयोगशास्त्रं सिद्धं तत्तु समयिनां मध्ये श्रीचक्रमेवं चन्द्रमण्डलस्य षोडशकलात्मकत्वात् श्रीविद्याया प्रतिपादि षोडशादिनेषु कलावृद्धिक्षयो वच्यमाणत्वात् चन्द्रमण्डलमेतदेव बाह्यास्थितिमपि चन्द्रमण्डलं श्रीचक्रमेवेति सुभगोदय व्याख्याने निर्देशितं तत्तु महारहस्यम् अतः शिरस्थित सहस्र दलकमलान्तर्गत श्रीचक्रात्मक शशिबिम्ब श्रीचक्रात्मकं शशिबिम्ब मध्ये स्थिताया भगवत्या चरणकमल निर्णीजन जलये सुधामयै साधकस्य सकल शरीरं सम्प्लाव्य पुनः भुजङ्गरूपेणम् आधारकुण्डं प्रविश्य सुषुम्नामवष्टभ्ये सा भगवती सोऽपीति यथोक्तं भामकेश्वरमहातन्त्रे भुजङ्गाकाररूपेण मूलाधारं समाश्रिता शक्ति कुण्डलिनी नाम विशतन्तुनिवाम् आशुवाचनप्रभा विद्युन्निवेत्यर्थम् मूलकन्दं फणाग्रेणं तष्टवा कमलकन्दवत् मुखेन पुच्छं सङ्ग्रियं भ्रमरन्ध्रं समाश्रित मधुमासनगत स्वस्थो उदमा कुच्चय साधक वायोर्धर्वगतिं कुर्वन् कुम्भकाभीष्टमानस वायव्याघातवसादग्नि स्वादिष्टानगतो ज्वलनाघातपवनाघातैरुन्निद्रितो विराट रुद्रग्रन्थि ततो विद्वा विष्णुग्रन्थि विन्यसत् ब्रह्मग्रन्थि च विद्वैतो कमलानि विनत्ति षट् सहस्रकमले शक्ति शिवेन स मोदते सा चावस्था पराज्ञया शैवं निवृत्तिकारणमिति श्रुतिरपि भगवत्या चरणाम्बुज सुधाधारासारै प्रपञ्चे सञ्चनं प्रतिपादयतीतः लोकस्य द्वारमर्चे मत्पवित्रं ज्योतिष्मद्भाजमानं मास्तुम् अमृतस्य धारा बौधातोहमानं
चरणं नो लोके सुदितान् ददातु अस्यार्थं लोकस्य सो निवासस्थानस्य साम्युज्यस्य वा साष्टर्यादेर्वा ब्रह्मलोकदेर्वा द्वारं तत्प्रापकमित्यर्थम् अर्चिमतम् अर्चिषि मयूखा अस्य सन्तीति अर्चिमत अर्चिस्मदीत्यर्थ छान्दस सकार लोभं मयूखा किरणा पवित्रं स्वयमति शुद्धम् अन्ये शुद्धिहेतुश्च ज्योतिष्म विराजमानं स्वतोक्तिमृडनम् अर्चिस्मतस्तुत्यर्थं यदा त्रिखण्डं मातृकाचक्रं सोमसूर्यानलात्मकम् इति पच्यते अर्चिस्मतम् इत्यनेनं आग्नेयार्चिष्टाष्टोत्तरशतं कथ्यन्ते ज्योतिष्मतम् इत्यनेनं येन्दवानि षट्त्रिंशतोत्तरशतं ज्योतिषी निर्दश्यन्ति मासोत इत्यनेनं भानवीयानि षोडशोत्तरशतं मांसी किरणा संगृह्यन्ते एतच्च छितौ षट्पञ्चाशत् इति श्लोकव्याख्यानावसारे निपुणतरमुपपादयेभ्याम् अमृतस्य धारा सुधा प्रवाहन् बहुधा बहुकारेण द्विसप्ततिसहस्रनाडी मार्गेषु दोहमानं किरते चन्द्रमण्डलगत सुधाधारा प्रवाहन् निर्णे जनपवित्रितानं वर्षदित्यर्थं तच्चरणम् चरणब्दो नपुंसक पदङ्घ्रिश्चरणो स्त्रियाम् इत्यामर नास्मान् साधकान् लोके प्रपञ्चे सुदितान् तृप्तान् यथा सञ्जात बुद्धिप्रकाशान् सुदीय कृत्वा ददातु पुष्णातु नोन्नेयं मन्त्रम् अपागाशिष्टिषु याज्यत्येनाम्नाम्नत मन्त्राणां समवेतार्थं प्रकाशनशीलत्वात् चरणाय स्वाहा इति चतुर्थीर्थोऽपि हितशब्दैश्चैव देवता तत्त्वात् एतद्व्याख्यान न संगच्छते इति चेत् उचेत अत्राहु भगवत्पादा सिद्धमन्नं परित्यज्यं भिक्षामटति दुर्मति इति अयमासाय वेदस्य संकृति कत्वा सिद्धे फलदानसमर्थत्येनं सर्वविद्वोदभिमतं वृत्तिव्यवहारा वैशीत शक्तिकं लोकस्य द्वारम् इत्यादि विशेषणं विशिष्टत्वां भगवत्याचरणमेव चरणाय स्वाहा इत्येतं चरणशब्दे नामिदीयतम् इति पूर्वश्लोके इन्दुमण्डलात्मकं श्रीचक्रमित्युक्तं तदेव श्रीचक्रम् उपदिशति चतुर्भिः श्रीकण्ठैः शिवयुवतीभिः पञ्चभिरपि प्रभिन्नाभिः शम्भो नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारि सदसु दलकलाश्रय त्रिवलय त्रिरेखाभिः सार्धं तव शरणकोणा परिणता चतुर्भिः चतुसंख्या संख्ये श्रीकण्ठं शृणाति हिनस्तीति श्रीविषं कण्ठे यस्यासौ श्रीकण्ठहरते कोणा अपि श्रीकण्ठः तादात्म्यात् तत्पद्येपदेशं मत एव बहुवचनसिद्धि श्रीकण्ठात्मकैरित्यर्थं शिवयुवतीभिः शक्तिभिः पूर्वबहुवचनसिद्धि शक्त्यात्मकैरित्यर्थं पञ्चभिः अपि शब्दो भेदे प्रभिन्नाभिः प्रकर्षेण भिन्नाभिः प्रकर्षस्तु शिवशक्ति चक्रमध्ये
वैन्दवस्थानस्य विद्यमानत्वात् एतच्च समयमतेनं सृष्टिक्रमेणं पञ्चचक्रलेखनीयम् कौलमतीनं सहस्रारक्रमेणं नवयोनिचक्रलेखने ऊर्ध्वरवादो मुखतया अवस्थिति प्रभिन्नत्वं ज्ञेयम् तेनो वयं पृथक् पृथकं स्थितमित्यर्थं शम्भो इति पञ्चमी शम्भु शब्देन चत्वारं श्रीकण्ठा उच्यन्ते नववी नवसङ्ख्ये अपि शब्दो वच्यमाण बहुल्यं समुच्चिते समुच्चीनोति मूलप्रकृतिभिः प्रपञ्चस्य मूलकारणै अतएव तेषां योनिशब्देन व्यवहारं नवयोनयो नवधात्वात्मका तथा चोक्तं कामिकायम् त्वं सृजं समेदो स्थितधातव शक्तिमूलका मज्जा शुक्लप्राणा जीवो धातव शिवमूलका नवधातुरयं देवो नवयोनि समुद्भव दशमी योनिरेवैव परा शक्तिस्तदीश्वरीति दशमी योनि वैन्दवस्थानं तदीश्वरी तस्य देहस्यार्थम् एवं पिण्डाण्डमुत्पन्नं तद्ब्रह्माण्डमुद्भवो पञ्चभूतानि शाक्तानि मयादिनी शिवस्य तु माया च शुद्धविद्या च महेश्वर सदाशिवो पञ्चविंशति तत्त्वानि तत्रैवान्तर्भवतीति एकादशेन्द्रियाणि शब्दादीन् तन्मात्रा तत्शब्देन परां दृश्यन्ते शिवशक्त्यात्मकं विद्धि जगति चराचरम् चरं पिण्डाण्डम् अचरं ब्रह्माण्डमित्यर्थम् केतुत्तु एकपञ्चाशत्वान्यहो तथा हि पञ्चभूतानि तन्मात्र पञ्चकं चेन्द्रियाणि च ज्ञानेन्द्रियाणि पञ्चैव तथा कर्मेन्द्रियाणि च त्वागी धातवः सप्त पञ्चप्राणादिवायव स्वाङ्कृति ख्यातिगुणां प्रकृति पुरुषो रागो विद्या कला चैवं नियति काल एव च माया च शुद्धविद्या च महेश्वर सदाशिवो शक्तिश्च शिवतत्त्वं च तवात्वानि क्रमशो विदुइति एतान्येकपञ्चशतात्वानि वायव्यं समितादिशैव पुराणेषु सर्वेषु प्रतिपादितानि अस्यार्थं पञ्चभूतानि पृथिव्येप्तोजो पृथिव्यप्तेजो वायव्याकाशात्मकानि कार्याकारणरूपेण अवस्थितानि गन्धादि तन्मात्रा पञ्चकं पृथिव्यादीनां कारणभूतं ज्ञानेन्द्रियाणि श्रोत्रत्वको चिच्छु चक्षु घृणा चक्षुर्जिह्ना घ्राणात्मकानि श्रोत्रत्वकचक्षुर्जिह्ना घ्राणात्मकानि कर्मेन्द्रियाणि वाक्पाणि पायु पादपायोपस्थात्मकानि धातव त्वक् सृज समेदो स्थितमज्जा शुक्लानि वायव प्राणान् पानव्यानो दान समाना मनात्मिकां शक्ति अहङ्कृति अहंकारजनिका शक्ति ख्याति ज्ञानम गुणा सत्वरजस्तामसि प्रकृति मूल प्रकृति पुरुषो जीव राग इच्छा विद्या शास्त्रजनित विकल्प ज्ञानम कला षष्टि उत्तर 300 संख्यका नियति नियामिका शक्ति कालम समरण शक्ति माया इंद्रिय जालिका ज्ञानम शुद्ध विद्या मोचक ज्ञानम महेश्वर रजगुणाविष्ट सृष्टिकर्ता सदाशिव सृष्टि स्थितिकर्ता शक्ति महेश्वर सदाशिव योग रक्षण सर्जन शक्ति चकारात् कलात्मिका समारिणी शक्ति शिव तत्व शुद्ध बुद्ध मुक्त स्वरूपम एतेषु सर्वेषु तत्तेषु कतिचन तत्त्वानि कुत्रचिदन्तर्भवन्ति
कुत्रचिदन्तर्भवति भवन्ति त्वागेति सप्तधातव भूतेषु अन्तर्भवन्ति प्राणादिपायव वायव्यान्तर्भवन्ति अतो भूतेषु तेषाम् अन्तर्भाव अहङ्कारस्य मनस्यन्तर्भाव ख्यातिर्विद्यायाम् अन्तर्भाव गुणानां प्रकृत्यावन्तर्भाव प्रकृतेषु शक्तान्तर्भाव पुरुषस्य महेश्वरी अन्तर्भाव कलाया शुद्धविद्यायाम् अन्तर्भाव नियतेस्तु शक्तावेव अन्तर्भाव कालस्य महेश्वरी सदाशिवी चान्तर्भाव शक्तिस्तु शुद्धविद्यायाम् अन्तर्भाव शिवतत्त्वस्य सदाशिव तत्त्वत्यन्तर्भाव इति तत्त्वानि पञ्चविंशतिरेव पञ्चभूतानि तन्मात्र पञ्चकं पञ्च ज्ञानेन्द्रियाणि पञ्चकर्मेन्द्रियाणि मनस्तत्त्वं माया विशुद्धविद्या महेश्वर सदाशिवात्मकानि चत्वारि एतानि पञ्चविंशति तत्त्वानि सर्वसम्मतानि श्रुत्यनुगृहीतत्वात् तथा च श्रुति पञ्चविंशतात्मा भवति इति अतश्च षट्त्रिंशत्तत्त्वानीत्यादि तत्त्वविकल्पत्यानुसारेण पञ्चविंशति तत्त्वपर इत्यानुसन्धेयम् अतश्च सर्वतत्त्वातीतं शिवशक्तिसम्पुटं तस्मादेव जगदुत्पत्ति तदुक्तं शुभगोदये परोऽपि शक्तिरहितं शक्तं कर्तुं न किञ्चन सत्तस्यात् परे मेषानि शक्त्या युक्तो भवेत्येति अत्र बहुवक्तव्यमस्ति ततो शुभगोदय व्याख्यानावसरे निपुणतरमुपपादतस्माभिरीति अलमिति विस्तरेण प्रकृतिमनुसराम् चतुश्चत्वारिंशतं यत संख्या वसुदलकलास्र त्रिबलया त्रिरेखाभि वसुशब्देनम् अष्टसंख्या लक्ष्यति वसुदलम् अष्टदलं कलास्रं कला षोडशं तेन कलाशब्देन षोडशसंख्या लक्ष्यति अस्त्रशब्देन दलं लक्ष्यते अत कलास्रं षोडशदलमित्यर्थं त्रिवलयं त्रयाणां वलयानां संहारं त्रिवलयं त्रिमेखालयमित्यर्थं त्रिरेखा प्रकारवलयाकाररेखा भूपूर्वत्रयमित्यर्थम् एतच्च भूपूर्वत्रयं चतुर्दिक्षु द्वारयुक्तं तथा चोक्तम् बिन्दु त्रिकोण वशुकोण दशारयुग्मनो नागदल संयुक्तं षोडशारं त्रिभुपूरयुक्तं परितश्चातुर्धा श्रीचक्रमे तदुदितं परदेवताय सत्तट्टारगमं तां सामार्यनगरं तवम् इति अस्यार्थं सद्वा चतुर्द्वारमित्यर्थं छान्दसो वर्णलोपश्च अट्टारगमम् अट्टारै प्रकारवलये त्रिवि अगमं दुर्गमं तानि इमानि भूतानि भगवती तव नगरं पुरं श्रीचक्रात्मकं संहारमित्यर्थं पृथिव्यादि महेश्वरान्तानि तत्त्वानि तत्रैव लीयन्तम् इति तात्पर्यम् केचिदेवं व्याचच्छति संहारक्रमेण लेखनीयम् इति तन्नं कौलमतम् एवं संहारक्रमेण चक्रस्य लेखनीयत्वादिति ताभिः स तव भवत्या शरणं गृहं वैन्दवं मन्दिरं तच्चं कोणस्येति द्वन्द्वसमास ततः कोण चतुश्चत्वारि सदित्यर्थं ननु बिन्दु त्रिकोणत्यादिक्रमेण त्रिकोणबिन्दुभ्यां योगे षट्चत्वारि षट्कोणबिन्दु परित्यागे पञ्चचत्वारि षट्कोण इति चेत् सत्यं प्रस्तारवशात् त्रिकोणस्यादि स्थितं कोणद्वयम् अष्टकोणे अन्तर्गतं
ततश्च गुणाच त्वा